ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 13వ అధ్యాయం క్షేత్రక్షేత్రజ్ఞ విభాగ యోగం 22వ శ్లోకము. పురుషః ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగోస్య సదసద్యోని జన్మసు. ఎప్పుడైతే ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ త్రిగుణములను సుఖించదలచాడో అప్పుడు వాటి పట్ల గల ఆ మమకారాసక్తులే ఆ జీవాత్మకు ఉన్నతమైన జన్మ మరియు నీచ జన్మలకు కారణమగును. పురుషః పురుషः ప్రకృతిస్థో హి ప్రకృతిస్థో హి పురుషః ప్రకృతిస్థో హి పురుషः ప్రకృతిస్థో హి భుంక్తే భుङ्క్తే ప్రకృతిజాన్ గుణాన్ ప్రకృతిజాన్ గుణాన్ భుంక్తే ప్రకృతిజాన్ గుణాన్ భుङ्క్తే ప్రకృతిజాన్ గుణాన్ పురుషః ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ పురుషः ప్రకృతిస్థో హి భుङ्క్తే ప్రకృతిజాన్ గుణాన్ కారణం కారణం గుణసంగోస్య గుణసంగోస్య కారణం గుణసంగోస్య కారణం గుణసంగోస్య సదసద్యోని జన్మసు సదసద్యోని జన్మసు సదసద్యోని జన్మసు సదసద్యోని జన్మసు కారణం గుణసంగోస్య సదసద్యోని జన్మసు కారణం గుణసంగోస్య సదసద్యోని జన్మసు. పురుషః పురుషः ప్రకృతిస్థో హి ప్రకృతిస్థో హి పురుషః ప్రకృతిస్థో హి పురుషः ప్రకృతిస్థో హి భుంక్తే భుङ्క్తే ప్రకృతిజాన్ గుణాన్ ప్రకృతిజాన్ గుణాన్ భుంక్తే ప్రకృతిజాన్ గుణాన్ భుङ्క్తే ప్రకృతిజాన్ గుణాన్ పురుషః ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ పురుషः ప్రకృతిస్థో హి భుङ्క్తే ప్రకృతిజాన్ గుణాన్ కారణం కారణం గుణసంగోస్య గుణసంగోస్య కారణం గుణసంగోస్య కారణం గుణసంగోస్య సదసద్యోని జన్మసు సదసద్యోని జన్మసు సదసద్యోని జన్మసు సదసద్యోని జన్మసు కారణం గుణసంగోస్య సదసద్యోని జన్మసు కారణం గుణసంగోస్య సదసద్యోని జన్మసు. పురుషః ప్రకృతిస్థో హి పురుషः ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ భుङ्క్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగోస్య కారణం గుణసంగోస్య సదసద్యోని జన్మసు సదసద్యోని జన్మసు. పురుషః ప్రకృతిస్థో హి పురుషः ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ భుङ्క్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగోస్య కారణం గుణసంగోస్య సదసద్యోని జన్మసు సదసద్యోని జన్మసు. పురుషః ప్రకృతిస్థో హి. भुङ्क्ते प्रकृतिजान् गुणान्। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। सर्वं श्रीकृष्णार्पणमस्तु।